ओम श्री सीतारामचंद्राभ्यां नमः। षोडशसर्ग प्रशस्यतु प्रशस्तभ्यां सीतां तां हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चिन्ता परो भवत् स मुहूर्तमेव ध्यात्वा पार्श्वपर्याकुले क्षणा सीतामाश्रित्य तेजस्वी हनुमान विललापः मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीता हि दुःखार्था कालो हि दुरतिक्रमः रामस्य व्यवसायज्ञा लक्ष्मणस्य च धीमता नात्यर्थं शुभ्यते देवी गंगेव जलदागमे तुल्यशीलवयोवृत्तां तुल्याभिजनलक्षणां राघवोर्हति वैदेहीं तं चेयमसिते क्षणा तां दृष्ट्वा नभेमाभां लोककान्तामिव श्रियं जगाम मनसा रामं वचनं चेदमब्रवीत् अस्या हेतुर्विशालाख्या हतो बाली महाबलः रावणप्रतिमो वीर्ये कबन्धश्च निपातितः विराधश्च हतः संख्ये राक्षसो भीमविक्रमः वने रामेण विक्रम्य महेन्द्रेणेव संवरः 14,000 रक्षसां भीमकर्मणां निहतानि जनस्थाने शरेरग्निशिखोपमये खरश्च नेतः संख्ये त्रिशिराश्च निपातितः दूषणश्च महातेजा रामेण विदितात्मनः ऐश्वर्यं वानराणां च दुर्लभं बालिपालितम् अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकविस्तृतः सागरश्च मया क्रान्तः श्रीमान् नदीपति अस्या हेतुर्विशालाख्या पुरी चेयं निरीक्षिता यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत् अस्या कृते जगच्चापि युक्तमित्येव मे मतिः राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलां इयं सा धर्मशीलस्य जनकस्य महात्मनः सुता मैथिलराजस्य सीता भर्तृदृढव्रता उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते पद्मरेणुनिभैः किरणाशुभैः केदारपांशुभिः विक्रान्तस्यार्जशीलस्य संयुगे स्वनिवर्तिनः स्नुषा दशरथस्येषा ज्येष्ठा राज्ञो यशस्विनी धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः इयं सा दयिता भारजा राक्षसी वस्मागता सर्वान् भोगान् परित्यज्य भर्तृस्नेहबलात्कृता अचिन्तयित्वा कष्टानि प्रविष्टा निर्जनं वनं सन्तुष्टा फलमूलेन भर्तृशुश्रूषणा परा या परां भजते प्रीतिं वनेऽपि भवने यथा सेयं कनकवर्णाङ्गे नित्यं सुस्मितभासिनी सा ते यातना मेता अर्थानामभागिनी इमां तु शीलसम्पन्नां द्रष्टुमिच्छति राघवः रावणेन प्रमथितां प्रपामिव पिपासितः अस्या पुनूनं पुनर्लाभात् राघवः प्रीतिमेष्यति राजा राज्य परिभ्रष्टा पुनः प्राप्येव मेदिनीं कामभोगैः परित्यक्ता हीना बन्धुजनेन च धारयत्यात्मनो देहं तत्समागम काङ्क्षिणी नैषा पश्यति राक्षस्यो नेमान् पुष्पफलद्रुमान् एकस्थहृदयानूनं राममेवानुपश्यति भर्तानां परं नार्या शोभनं भूषणादपि एषा हि रहिता तेन शोभनार्हा न शोभते दुष्करं कुरुते रामो हीनो जदनया प्रभो धारयत्यात्मनो देहं न दुःखेनावसीदति इमामसितकेशान्तां शतपत्रनिभेक्षणां सुखार्हां दुःखितां ज्ञात्वा ममापि व्यथितं मनः क्षतिक्षमा पुष्करसन्निभेक्षणा या रक्षिता राघवलक्ष्मणाभ्यां सा राक्षसीभिर्विकृते क्षणाभिः संरक्षते सम्प्रति वृक्षमूले हिमतनलनीव नष्टशोभाभ्यसन परम्परया निपीड्यमाना सहचररहितेव चक्रवाकी जनकसुता कृपणां दशां प्रपन्ना अस्या हि पुष्पावनताग्रशाखा शोकं दृढं वै जनयन्त्यशोका हिमभ्यपायेन च शीतरश्मिरभ्युत्थितो नैकसहस्ररश्मिः इत्येवमर्थं कपिरन्ववेक्ष्य सीतेयमित्येव तु जातबुद्धिः संसृत्य तस्मिन् निशसादवृक्षे बलिहरीणां वृषभस्तरस्वी इत्यार्थ श्रीमद्रामायणे वाल्मीकि आदि काव्ये सुंदरकांड षोडशं श्री सीतारामचन्द्रार्पणमस्तु। अथ सप्तदशः सर्गः ततः कुमुदखण्डावो निर्मलं निर्मलोदयः प्रजगाम नभश्चन्द्रो हंसो नीलमिबोधकं साचिव्यमिव कुर्वन् स प्रभया निर्मलप्रभः चन्द्रमा रश्मिभिः सीते शिशेवे पवनात्मजं सददर्श ततः सीतां पूर्णचन्द्रनिभाननां शोकभारेणिवन्यस्तं भारेणावमिवां वसे दिदीक्षमानो वैदेहीं हनुमान् मारुतात्मज सददर्शा विदूरस्था राक्षसीर्घोरदर्शना एकाक्षीमेकवर्णां च कर्णप्रावर्णां तथा अकर्णां शङ्कुकर्णां च मस्तकोच्छ्वासनासिकम् अनिकायोत्तमाङ्गीं च तनुर्दीर्घशिरोधरां ध्वस्तकेशीं तथा केशीं केशकम्बलधारणीं लम्बकर्णललाटां च लम्बोदरपयोधरां लम्बोष्ठीं च बुकोष्ठीं च लम्बास्यां लम्बजानुकां हर्ष्वां दीर्घां च कुब्जां च विकटां वामनां तथा करालां भुग्नवक्त्रां च पिङ्गाक्षीं विकृताननां विकृताः पिङ्गलाः कालेः क्रोधनाः कलहप्रिया कालायस्महाशूला कूटमुद्गरधारिणी वराहमृगशार्दूला महिषाज शिवामुखा गजोष्ट्रहय पादाश्च निखातशिरसोपरा एकहस्तैकपादाश्च खरकर्ण्यस्वकर्णिका गोकर्णे हस्तिकर्णिश्च हरिकर्णिस्तथा परातिनाशाश्च काश्चिच्च तिर्जंगनाशा नासिका गजसन्निवनाशाश्च ललाटोच्छ्वासनासिका हस्तिपादा महापादा गोपादा पादचूलिका अतिमात्र शिरोग्रीवा अतिमात्र कुचोदरी
अतिमात्रास्य नेत्राश्च दीर्घजिह्वाननास्तथा अजामुखिर्हस्तिमुखिर्गोमुखी सुकरीमुखी हयुष्ट्रखरवक्त्राश्च राक्षसीर्घोरदर्शना शूलमुद्गरहस्ताश्च क्रोधना कलहप्रिया कराला धूम्रकेशिन्यो राक्षसीर्विकृतानना पिबन्ति सत्तं पानं सुरामांस सदा प्रिया मांससोनिर्दिग्धाङ्गिर्मांससोनित भोजना ताददर्श कपिश्रेष्ठो रोमहर्षन् दर्शना स्कन्दवन्तमुपासीनाः परिवार्य वनस्पतिं तस्याधस्ताच्च तां देवीं राजपुत्रीं अनिन्दितां लक्षयामास लक्ष्मीवान् हनुमान जनकात्मजां निष्प्रभां संतप्तां मलसंकुलमूर्धजां क्षीण पुण्यां च्युतां भूमौ तारां निपतितामिव चरित्रव्यपदेशाढ्यं भर्तृदर्शन दुर्गतां भूषणैरुत्तमैर्हीनां भर्तृवात्सल्यभूषितां राक्षसादिप्सन् रुद्धां बन्धुभिश्च विनाकृतां व्यूथां सिंहसंरुद्धां बद्धां गजवधूमिव चन्द्ररेखां पयोदान्ते शारदाभ्रैरिवावृतां क्लिष्टरूपामसंस्पर्शादयुक्तामिव बल्लकीं सतां भर्तृहिते युक्तामयुक्तां रक्षसां वशे अशोकवनिका मध्ये शोकसागरमाप्लुतां ताभिः परिवृतां तत्र सग्रहामिव रोहिणीम् ददर्श हनुमान तत्र लतामकुसुमामिव सामलेन च दिग्धांगी वपुषा चाप्यलंकृता मृणाली पंकदिग्धेव विभाति च न भाति च मलिनेन तु वस्त्रेण परिक्लिष्टेन भामनीं संवृतां मृगशावाक्षीं ददर्श हनुमान कपे तां देवीं दीनवदनां मदीनां भर्तृते सा रक्षितां स्वेन शीलेन सीतामसितलोचनां तां दृष्ट्वा हनुमान सीतां मृगशावनिवेक्षणां मृगकन्यामिव त्रस्तां वीक्षमाणां समन्तता दहन्तीमिव निःश्वासैर्वृक्षान् पल्लवधारिणः सङ्घातमिव शोकानां दुःखस्योर्मिविबोध्यतां तां क्षमां सुविभक्तांगीं विनाभरण शोभनीं प्रहर्षमतुलं लेभे मारुतिः प्रेक्ष्य मैथिलीं हर्षजानि च स्वश्रुणी तां दृष्ट्वा मदिरेक्षणां मुमोच हनुमांस्तत्र नमश्चक्रे च राघवं नमस्कृत्वाथ रामाय लक्ष्मणाय च वीर्यवान् सीतादर्शन संहृष्टो हनुमान संवृतो भवत् इत्यार्थे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुंदरकांडे सप्तदशं श्री सीतारामचन्द्रार्पणम् अस्तु। अथ अष्टादशः सर्ग तथा विप्रेक्ष्यमाणस्य वनं पुष्पितपादपं विचिन्वितस्य वैदेहीं किञ्चित् शेषा निशा भवत् षडङ्गवेदविदुषां क्रतुप्रवर्यादीनां सुस्रावब्रह्मघोषांस विरात्रे ब्रह्मरक्षसाम् अथ मंगलवादित्रे शब्दै स्तोत्र मनोहरे प्राबोध्यत महाबाहुर्दशग्रीवो महाबल विबुध्यतु महाभागो राक्षसेन्द्र प्रतापवान् शस्त्रमाल्यम्बरधरो वैदेही मन्वचिन्तयत् भृशं नियुक्तस्तस्यां च मदनेन मदोत्कट न तु तं राक्षस कामं ससाकात्मनि गुहितुम् सर्वाभरणैर्युक्तो बिभ्रच्छीयमनुत्तमां तां नगैर्विविधैर्जुष्टां सर्वपुष्पफलोपगये वृतां पुष्करिणीभिश्च नानापुष्पोपशोभितां मद सदा मत्तैश्च विगैर्विचित्रां परमाद्भुते इहा मृगैश्च विविधैर्वृतां दृष्टिमनोहरे वीथिः सम्प्रेक्ष्यमाणश्च मणिकाञ्चनतोरणां नानामृगगणाकीर्णां फले प्रपतितैर्वृताम् अशोकवनिकामेव प्राविशत् सन्ततद्रुमाम् अङ्गनाः सतमात्रं तु तं व्रजन्तमनुव्रजन् महेन्द्रमिव पौलस्त्यं देवगन्धर्वयोषितः दीपिका कांचनी काशी जगृहुस्तत्र योषिता बालव्यजनहस्ताश्च तालवृन्तानि चापराः कांचनैश्चैव भृङ्गारैर्जहरू जहरुसलिलमग्रता मण्डलाग्रावशिष्यैव गृह्यान्याः पृष्ठतो ययुः काचिद्रत्नमयीं पात्रीं पूर्णां पानस्य भाजतीं दक्षिणेनैव तदा जग्राह पाणिना राजहंसप्रतिकाशं छत्रं पूर्णशशिप्रभं सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो ययो निद्रामदपरिताक्ष्यो रावणस्योत्तमस्त्रियः अनुजग्मुः पतिं वीरं घनं विद्युल्लता इव व्याविद्धारकेयूराः समामृदितवर्णकाः समागलितकेशान्ताः सस्वेदवदनास्तथा घूर्णयन्त्यो मदशेषेण निद्रया च शुभानना स्वेदकृष्टाङ्गकुसुमा समाल्याकुलमूर्धजा प्रयान्तं नैरित्पतिं नार्यो मदिर्लोचना बहुमानाच्च कामाच्च प्रियभार्दास्तमन्वयुः स च कामपराधीनः पतिस्तासां महाबला सीतासक्तमना मन्दो मन्दाञ्चित गतिर्बभो ततः काञ्चीनिनादं च नूपुराणां च निःस्वनं शुश्राव परमस्त्रीणां कपिर्मारुतनन्दन तं चाप्रतिमकर्माणामचिन्त्यबलपौरुषं द्वारदेशमनुप्राप्तं ददर्श हनुमान् कपि दीपिकाभिरणेकाभिः समन्तादभासितं गन्धतैलाभिषिक्ताभिर्ध्रियमानाभिरग्रतः कामदर्पमदिर्युक्तं जिह्म ताम्रायति क्षणं समक्षमिव कन्दर्पमपविद्धसरासनं मथितामृतफेनाभ मरजो वस्त्रमुत्तमं स्वपुष्पमवकर्षन्तं विमुक्तं सक्तमङ्गदे तं पत्रविड्पेलीनः पत्रपुष्पशतावृतः समीपमुपसङ्क्रान्तं विज्ञातमुपचक्रमे अवेक्षमाणस्तु तदा ददर्श कपिकुञ्जरा रूपयौवनसम्पन्ना रावणस्य वरस्त्रियः ताभिः परिवृतो राजा स्वरूपाभिर्महायसा तन्मृगद्विजसङ्घुष्टं प्रविष्टः
प्रमदावनं क्षीवो विचित्राभरणः शङ्कुकर्णो महाबल तेन विस्त्रवसा पुत्रः सदृष्टो राक्षसाधिप वृतः परं नारीभिस्ताराभिर्विचन्द्रमा तं ददर्श महातेजास्तेजोवन्तं महाकपि रावणोऽयं महाबाहुरिति सञ्चिन्त्य वानरः स्वयमेव पुरासेते पुरमध्ये गृहोत्तमे अवप्लुतो महातेजा हनुमान् मारुतात्मजः स तथाप्युग्धतेजः स विनिर्धूतस्तस्य तेजसा पत्रे गुह्यान्तरे शक्तो मतिमान् संवृतो भवत् स तामसित्केशान्तं शुश्रोणीं संहतस्तनीं दिदृक्षुरसितापाङ्गीमुपावर्तत रावण इत्यार्थे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे 18 सर्गः। ओं श्री सीतारामचन्द्रार्पणमस्तु। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद पुरुषोत्तम।